श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 39 सर्गः। तां रात्रिम् उषितास्तत्र सुवेले हरिपुङ्गवाः लङ्कायां ददृशुः वीराः वनान्युपवनानि च। समसौम्यानि रम्याणि विशालान्यायतानि च दृष्टिरम्याणि ते दृष्ट्वा बभूवुः जातविस्मयाः। चम्पकाशोकपुन्नागसालतालसमाकुला तमालवनसञ्छन्ना नागमाला समावृता। हिन्तालैः अर्जुनैर्नीपैः सप्तपर्णैश्च पुष्पितैः तिलकैः कर्णिकारैश्च पाटलैश्च समन्ततः। शुशुभे पुष्पिताग्रैश्च लतापरिगतैर्द्रुमैः लङ्का बहुविधैर्दिव्यैः यथेन्द्रस्यामरावती। विचित्रकुसुमोपेतैः रक्तकोमलपल्लवैः शाद्वलैश्च तथा नीलैः चित्राभिः वनराजिभिः। गन्धाढ्यान्यभिरम्याणि पुष्पाणि च फलानि च धारयन्त्यगमास्तत्र भूषणानीव मानवाः। तच्चैत्ररथसङ्काशम् मनोज्ञं नन्दनोपमं वनं सर्वर्तुकं रम्यं शुशुभे षट्पदायुतम्। नत्यूहकोयष्टिभकैः नृत्यमानैश्च बर्हिभिः ऋतं परभृतानाञ्च शुश्रुवुः वननिर्झरे। नित्यमत्तविहङ्गानि भ्रमराचरितानि च कोकिलाकुलषण्डानि विहगाभिरुतानि च। भृङ्गराजाभिगीतानि भ्रमरैः सेवितानि च कोणालकविघुष्टानि सारसाभिरुतानि च विविशुस्ते ततस्तानि वनान्युपवनानि च। हृष्टाः प्रमुदिता वीराः हरयः कामरूपिणः तेषां प्रविशतां तत्र वानराणां महौजसां पुष्पसंसर्गसुरभिः ववौ घ्राणसुखोऽनिलः। अन्ये तु हरिवीराणां यूथान्निष्क्रम्य यूथपाः सुग्रीवेणाभ्यनुज्ञाताः लङ्कां जग्मुः पताकिनीम्। वित्रासयन्तो विहगान् त्रासयन्तो मृगद्विपान् कम्पयन्तश्च तां लङ्कां नादैस्ते नदतां वराः। कुर्वन्तस्ते महावेगाः महीं चरणपीडितां रजश्च सहसैवोर्ध्वं जगामचरणोत्थितम्। रुक्षाः सिंहावराहाश्च महिषावारणा तेन शब्देन वित्रस्ताः जग्मुर्भीता दिशो दश।
शिखरं तत्त्रिकूटस्य प्रांशुचैकं दिविस्पृशं समन्तात् पुष्पसञ्छन्नं महारजतसन्निभम् शतयोजनविस्तीर्णं विमलं चारुदर्शनं श्लक्ष्णं श्रीमन्महच्चैव दुष्प्रापं शकुनैरपि मनसापि दुरारोहं किं पुनः कर्मणा जनैः निविष्टा तत्र शिखरे लङ्का रावणपालिता शतयोजनविस्तीर्णा 30 योजनमायता सा पुरी गोपुरैः उच्चैः पाण्डुराम्बुदसन्निभैः काञ्चनेन च सालेन राजतेन च शोभिता प्रासादैश्च विमानैश्च लङ्का परमभूषिता घनैरिवातपापाये मध्यमं वैष्णवं पदम् यस्यां स्तम्भसहस्रेण प्रासादः समलङ्कृतः कैलासशिखराकारः दृश्यते खमिवोल्लिखन् चैत्यः स राक्षसेन्द्रस्य बभूव पुरभूषणम् बलेन रक्षसां नित्यं यः समग्रेण रक्ष्यते मनोज्ञां काननवतीं पर्वतैरुपशोभितां नानाधातुविचित्रैश्च उद्यानैरुपशोभिताम् नानाविहङ्गसङ्घुष्टां नानामृगनिषेवितां नानाकाननसन्तानां नानाराक्षससेवितां तां समृद्धार्थां लक्ष्मीवान् लक्ष्मणाग्रजः रावणस्य पुरीं रामः ददर्श सह वानरैः तां महागृहसम्बाधां दृष्ट्वा लक्ष्मणपूर्वजः नगरीम् अमरप्रख्यः विस्मयं प्राप वीर्यवान् तां रत्नपूर्णां बहुसंविधानां प्रासादमालाभिरलङ्कृताञ्च पुरीं महायन्त्रकवाटमुख्यां ददर्श रामो महता बलेन इति आर्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 39 सर्गः।